स्तोत्रम् या कुन्देन्दुतुषारहारधवळा या शुभ्रवस्त्रावृता या वीणा वरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माश्च्युतशङ्करप्रभृतिभिर्देवैः सदा पूजिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा दोर्भियुक्ता चतुर्भिः स्फटिकमणिमयि अक्षमालां दधाना हस्तेनैकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण भासाकुन्देन्दुशङ्खस्फटिकमणिनिभा भासमानासमाना सा मे वाग्देवतेहं निवसतु वदने सर्वदा सुप्रसन्ना सुरा सुरा सेवितपादपङ्कजा करे विराजत्कमनीयपुस्तका पत्नी कमलासनस्थिता सरस्वती नृत्यतु वाचि मे सदा सरस्वती सरसिजकेसरप्रभा तपस्विनी श्रितकमलासनप्रिया घनस्तनी कमलविलोललोचना मनस्विनी भवतु वरप्रसादिनी सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा नमस्तुभ्यं सर्वदेवि नमो नमः शान्तरूपे शशिधरे सर्वयोगे नमो नमः नित्यानन्दे निराधारे निष्कलायै नमो नमः विद्याधरे विशालाक्षि शुद्धज्ञाने नमो नमः शुद्धस्फटिकरूपायै सूक्ष्मरूपे नमो नमः शब्दब्रह्मिचतुर्हस्ते सर्वसिद्ध्यै नमो नमः मुक्तालङ्कृतसर्वाङ्गे मूलाधारे नमो नमः मूलमन्त्रस्वरूपायै मूलशक्त्यै नमो नमः मनोन्मणिमहाभोगे वागेश्वरि नमो नमः वाग्म्यै वरदहस्तायै वरदायै नमो नमः वेदायै वेदरूपायै वेदान्तायै नमो नमः गुणदोषविवर्जिन्यै गुणदीप्त्यै नमो नमः सर्वज्ञाने सदानन्दे सर्वरूपे नमो नमः सम्पन्नाय कुमार्यै च सर्वज्ञेते नमो नमः योगानार्ये उमादेव्ये योगानन्दे नमो नमः दिव्यज्ञानत्रिनेत्राये दिव्यमूर्त्ये नमो नमः अर्धचन्द्रजटाधारी चन्द्रबिम्बे नमो नमः चन्द्रादित्यजटाधारी चन्द्रबिम्बे नमो नमः अणुरूपे महारूपे विश्वरूपे नमो नमः अणिमाद्यष्टसिद्ध्यै च आनन्दायै नमो नमः ज्ञानविज्ञानरूपायै ज्ञानमूर्त्यै नमो नमः नानाशास्त्रस्वरूपायै नानारूपे नमो नमः पद्मजा पद्मवंशा च पद्मरूपे नमो नमः परमेष्ट्यै परामूर्त्यै नमस्ते पापनाशिनी महादेव्यै महाकाल्यै महालक्ष्म्यै नमो नमः ब्रह्मविष्णुशिवायै च ब्रह्मनार्यै नमो नमः कमलाकरपुष्पा च कामरूपे नमो नमः कपाली कर्मदीप्तायै कर्मदायै नमो नमः सायं प्राप्तः पटे नित्यं षण्मासा सिद्धिरुच्यते घोरव्याघ्रभयं नास्ति पठतां शृण्वतामपि इत्थं सरस्वतीस्तोत्रम् अगस्त्यमुनिवाचकं सर्वसिद्धिकरं नृणां सर्वपापप्रणाशनम् इति श्रीसरस्वतीस्तोत्रं सम्पूर्णम्